श्रीबद्रीनारायणस्तोत्रम्। यो नारायण आत्मरूपीति यज्जानाम्यहं तत्त्वतः, यस्मिन् सर्वमिदं प्रकल्पितमहोरज्वां यथा हि वृथा। मायया विनिवर्तकं निजमहो ब्रह्मेति यः श्रूयते, नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम्। ब्रह्मैक्यं निजपावनं सुरुचिरं मायाविहीनं परम्, ज्ञात्वा सर्वमतीत्य मयिकमिदं जीवेश विश्वादिकम्। यस्मिन् नित्यमहं जले जलमिव प्राप्यैकतां संस्थितः, नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम्। एकस्मिन् कथमीदृशं जगदिदं मायापि वा भाव्यते, नैकस्मिन्नितरस्य भाविति यत् सत्यं श्रुतेः सम्मतम्। द्वैतं हेतुरहो भयस्य गदितं ज्ञात्वैक्यमालम्बय च, नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम्। वन्ध्यापुत्रजनिर्यथैव किल धेतुस्तथैव मृषा विश्वं, तस्यश्च कारणं तदपि चेन्मिथेन्द्रजालादिवत्। यस्मिन्नैव जगन्न हेतुरपि या मायास्य वा प्रस्फुरेत्, नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम्। भ्रान्तयुत्थं यदि वा भवेद् भवतु तज्जीवेश विश्वादिकम्, मायामात्रमिदं न मेऽस्ति नितरां भ्रान्तेरधिष्ठानतः। यस्मिन् ब्रूम्नि नरश्च यो विदिति वा नामापि न श्रूयते, नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम्। जीवनमुक्तिप्रदं शुद्धं श्रीनारायणपञ्चकम्, पठनाच्च श्रवणादस्य जीवनमुक्तिं वाप्नुयात्। यो नारायण आत्मरूपीति यज्जानाम्यहं तत्त्वतः, यस्मिन् सर्वमिदं प्रकल्पितमहोरज्वां यथा हि वृथा। मायया विनिवर्तकं निजमहो ब्रह्मेति यः श्रूयते, नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम्। ब्रह्मैक्यं निजपावनं सुरुचिरं मायाविहीनं परम्, ज्ञात्वा सर्वमतीत्य मयिकमिदं जीवेश विश्वादिकम्। यस्मिन् नित्यमहं जले जलमिव प्राप्यैकतां संस्थितः, नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम्। एकस्मिन् कथमीदृशं जगदिदं मायापि वा भाव्यते, नैकस्मिन्नितरस्य भाविति यत् सत्यं श्रुतेः सम्मतम्। द्वैतं हेतुरहो भयस्य गदितं ज्ञात्वैक्यमालम्बय च, नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम्। वन्ध्यापुत्रजनिर्यथैव किल धेतुस्तथैव मृषा विश्वं, तस्यश्च कारणं तदपि चेन्मिथेन्द्रजालादिवत्।
यस्मिन्नैव जगन्न हेतुरपि या मायास्य वा प्रस्फुरेत् नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम्। भ्रान्तयुत्थं यदि वा भवेद् भवतु तज्जीवेश विश्वादिकं मायामात्रमिदं न मेऽस्ति नितरां भ्रान्तेरधिष्ठानतः। यस्मिन् भ्रूम्नि नरश्च यो विदिति वा नामापि न श्रूयते नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम्। जीवनमुक्तिप्रदं शुद्धं श्रीनारायणपञ्चकं पठनाच्च श्रवणादस्य जीवनमुक्तिं वाप्नुयात्। यो नारायण आत्मरूपीति यज्जानाम्यहं तत्त्वतः यस्मिन् सर्वमिदं प्रकल्पितमहोरज्वां यथा हि वृथा मायया विनिवर्तकं निजमहो ब्रह्मेति यः श्रूयते नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम्। ब्रह्मैक्यं निजपावनं सुरुचिरं मायाविहीनं परं ज्ञात्वा सर्वमतीत्य मयिकमिदं जीवेश विश्वादिकं यस्मिन् नित्यमहं जले जलमिव प्राप्यैकतां संस्थितः नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम्। एकस्मिन् कथमीदृशं जगदिदं मायापि वा भाव्यते नैकस्मिन्नितरस्य भाविति यत्सत्यं श्रुतेः सम्मतम् द्वैतं हेतुरहो भयस्य गदितं ज्ञात्वैक्यमालम्बय च नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम्। वन्ध्यापुत्रजनिर्यथैव किल धेतुस्तथैव मृषा विश्वं तस्यश्च कारणं तदपि चेन्मिथेन्द्रजालादिवत् यस्मिन्नैव जगन्न हेतुरपि या मायास्य वा प्रस्फुरेत् नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम्। भ्रान्तयुत्थं यदि वा भवेद् भवतु तज्जीवेश विश्वादिकं मायामात्रमिदं न मेऽस्ति नितरां भ्रान्तेरधिष्ठानतः। यस्मिन् भ्रूम्नि नरश्च यो विदिति वा नामापि न श्रूयते नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम्। जीवनमुक्तिप्रदं शुद्धं श्रीनारायणपञ्चकं पठनाच्च श्रवणादस्य जीवनमुक्तिं वाप्नुयात्। यो नारायण आत्मरूपीति यज्जानाम्यहं तत्त्वतः यस्मिन् सर्वमिदं प्रकल्पितमहोरज्वां यथा हि वृथा मायया विनिवर्तकं निजमहो ब्रह्मेति यः श्रूयते नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम्। ब्रह्मैक्यं निजपावनं सुरुचिरं मायाविहीनं परं ज्ञात्वा सर्वमतीत्य मयिकमिदं जीवेश विश्वादिकं यस्मिन् नित्यमहं जले जलमिव प्राप्यैकतां संस्थितः
नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम् एकस्मिन् कथमीदृशं जगदिदं मायापि वा भाव्यते नैकस्मिन्नितरस्य भाविति यत् सत्यं श्रुतेः सम्मतम् द्वैतं हेतुरहो भयस्य गदितं ज्ञात्वैक्यमालम्बय च नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम् वन्ध्यापुत्रजनिर्यथैव किल धेतुस्तथैव मृषा विश्वं तस्यश्च कारणं तदपि चेन्मिथेन्द्रजालादिवत् यस्मिन्नैव जगन्न हेतुरपि या मायास्य वा प्रस्फुरेत् नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम् भ्रान्तयुत्थं यदि वा भवेद् भवतु तज्जीवेश विश्वादिकं मायामात्रमिदं न मेऽस्ति नितरां भ्रान्तेरधिष्ठानतः यस्मिन् भ्रूम्नि नरश्च यो विदिति वा नामापि न श्रूयते नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम् जीवनमुक्तिप्रदं शोद्धं श्रीनारायणपञ्चकम् पठनाच्च श्रवणादस्य जीवनमुक्तिं वाप्नुयात् यो नारायण आत्मरूपीति यज्जानाम्यहं तत्त्वतः यस्मिन् सर्वमिदं प्रकल्पितमहोरज्वां यथा हि वृथा मायया विनिवर्तकं निजमहो ब्रह्मेति यः श्रूयते नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम् ब्रह्मैक्यं निजपावनं सुरुचिरं मायाविहीनं परं ज्ञात्वा सर्वमतीत्य मयिकमिदं जीवेश विश्वादिकम् यस्मिन् नित्यमहं जले जलमिव प्राप्यैकतां संस्थितः नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम् एकस्मिन् कथमीदृशं जगदिदं मायापि वा भाव्यते नैकस्मिन्नितरस्य भाविति यत् सत्यं श्रुतेः सम्मतम् द्वैतं हेतुरहो भयस्य गदितं ज्ञात्वैक्यमालम्बय च नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम् वन्ध्यापुत्रजनिर्यथैव किल धेतुस्तथैव मृषा विश्वं तस्यश्च कारणं तदपि चेन्मिथेन्द्रजालादिवत् यस्मिन्नैव जगन्न हेतुरपि या मायास्य वा प्रस्फुरेत् नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम् भ्रान्तयुत्थं यदि वा भवेद् भवतु तज्जीवेश विश्वादिकं मायामात्रमिदं न मेऽस्ति नितरां भ्रान्तेरधिष्ठानतः यस्मिन् भ्रूम्नि नरश्च यो विदिति वा नामापि न श्रूयते नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम् जीवनमुक्तिप्रदं शोद्धं श्रीनारायणपञ्चकम् पठनाच्च श्रवणादस्य जीवनमुक्तिं वाप्नुयात्।
यो नारायण आत्मरूपीति यज्जानाम्यहं तत्त्वतः यस्मिन् सर्वमिदं प्रकल्पितमहोरज्वां यथा हि वृथा मायया विनिवर्तकं निजमहो ब्रह्मेति यः श्रूयते नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम् ब्रह्मैक्यं निजपावनं सुरुचिरं मायाविहीनं परं ज्ञात्वा सर्वमतीत्य मयिकमिदं जीवेश विश्वादिकं यस्मिन् नित्यमहं जले जलमिव प्राप्यैकतां संस्थितः नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम् एकस्मिन् कथमीदृशं जगदिदं मायापि वा भाव्यते नैकस्मिन्नितरस्य भाविति यत्सत्यं श्रुतेः सम्मतम् द्वैतं हेतुरहो भयस्य गदितं ज्ञात्वैक्यमालम्बय च नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम् वन्ध्यापुत्रजनिर्यथैव किल धेतुस्तथैव मृषा विश्वं तस्यश्च कारणं तदपि चेन्मिथेन्द्रजालादिवत् यस्मिन्नैव जगन्न हेतुरपि या मायास्य वा प्रस्फुरेत् नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम् भ्रान्तयुत्थं यदि वा भवेद् भवतु तज्जीवेश विश्वादिकं मायामात्रमिदं न मेऽस्ति नितरां भ्रान्तेरधिष्ठानतः यस्मिन् ब्रूम्नि नरश्च यो विदिति वा नामापि न श्रूयते नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम् जीवनमुक्तिप्रदं शुद्धं श्रीनारायणपञ्चकं पठनात् च श्रवणादस्य जीवनमुक्तिं वाप्नुयात् यो नारायण आत्मरूपीति यज्जानाम्यहं तत्त्वतः यस्मिन् सर्वमिदं प्रकल्पितमहोरज्वां यथा हि वृथा मायया विनिवर्तकं निजमहो ब्रह्मेति यः श्रूयते नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम् ब्रह्मैक्यं निजपावनं सुरुचिरं मायाविहीनं परं ज्ञात्वा सर्वमतीत्य मयिकमिदं जीवेश विश्वादिकं यस्मिन् नित्यमहं जले जलमिव प्राप्यैकतां संस्थितः नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम् एकस्मिन् कथमीदृशं जगदिदं मायापि वा भाव्यते नैकस्मिन्नितरस्य भाविति यत्सत्यं श्रुतेः सम्मतम् द्वैतं हेतुरहो भयस्य गदितं ज्ञात्वैक्यमालम्बय च नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम् वन्ध्यापुत्रजनिर्यथैव किल धेतुस्तथैव मृषा विश्वं तस्यश्च कारणं तदपि चेन्मिथेन्द्रजालादिवत् यस्मिन्नैव जगन्न हेतुरपि या मायास्य वा प्रस्फुरेत्
नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम् भ्रान्तयुत्थं यदि वा भवेद् भवतु तज्जीवेश विश्वादिकं मायामात्रमिदं न मेऽस्ति नितरां भ्रान्तेरधिष्ठानतः यस्मिन् भ्रूम्नि नरश्च यो विदिति वा नामापि न श्रूयते नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम् जीवनमुक्तिप्रदं शुद्धं श्रीनारायणपञ्चकं पठनाच्च श्रवणादस्य जीवनमुक्तिं वाप्नुयात् यो नारायण आत्मरूपीति यज्जानाम्यहं तत्त्वतः यस्मिन् सर्वमिदं प्रकल्पितमहोरज्वां यथा हि वृथा मायया विनिवर्तकं निजमहो ब्रह्मेति यः श्रूयते नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम् ब्रह्मैक्यं निजपावनं सुरुचिरं मायाविहीनं परं ज्ञात्वा सर्वमतीत्य मयिकमिदं जीवेश विश्वादिकं यस्मिन् नित्यमहं जले जलमिव प्राप्यैकतां संस्थितः नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम् एकस्मिन् कथमीदृशं जगदिदं मायापि वा भाव्यते नैकस्मिन्नितरस्य भाविति यत्सत्यं श्रुतेः सम्मतम् द्वैतं हेतुरहो भयस्य गदितं ज्ञात्वैक्यमालम्बय च नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम् वन्ध्यापुत्रजनिर्यथैव किल धेतुस्तथैव मृषा विश्वं तस्यश्च कारणं तदपि चेन्मिथेन्द्रजालादिवत् यस्मिन्नैव जगन्न हेतुरपि या मायास्य वा प्रस्फुरेत् नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम् भ्रान्तयुत्थं यदि वा भवेद् भवतु तज्जीवेश विश्वादिकं मायामात्रमिदं न मेऽस्ति नितरां भ्रान्तेरधिष्ठानतः यस्मिन् भ्रूम्नि नरश्च यो विदिति वा नामापि न श्रूयते नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम् जीवनमुक्तिप्रदं शुद्धं श्रीनारायणपञ्चकं पठनाच्च श्रवणादस्य जीवनमुक्तिं वाप्नुयात् यो नारायण आत्मरूपीति यज्जानाम्यहं तत्त्वतः यस्मिन् सर्वमिदं प्रकल्पितमहोरज्वां यथा हि वृथा मायया विनिवर्तकं निजमहो ब्रह्मेति यः श्रूयते नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम् ब्रह्मैक्यं निजपावनं सुरुचिरं मायाविहीनं परं ज्ञात्वा सर्वमतीत्य मयिकमिदं जीवेश विश्वादिकं यस्मिन् नित्यमहं जले जलमिव प्राप्यैकतां संस्थितः नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम्
एकस्मिन् कथमीदृशं जगदिदं मायापि वा भाव्यते नैकस्मिन्नितरस्य भाविति यत्सत्यं श्रुतेः सम्मतम् द्वैतं हेतुरहो भयस्य गदितं ज्ञात्वैक्यमालम्बय च नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम् वन्ध्यापुत्रजनिर्यथैव किल धेतुस्तथैव मृषा विश्वम् तस्यश्च कारणं तदपि चेन्मिथेन्द्रजालादिवत् यस्मिन्नैव जगन्न हेतुरपि या मायास्य वा प्रस्फुरेत् नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम् भ्रान्तयुत्थं यदि वा भवेद् भवतु तज्जीवेश विश्वादिकं मायामात्रमिदं न मेऽस्ति नितरां भ्रान्तेरधिष्ठानतः यस्मिन् भ्रूम्नि नरश्च यो विदिति वा नामापि न श्रूयते नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम् जीवनमुक्तिप्रदं शोद्धं श्रीनारायणपञ्चकं पठनाच्च श्रवणादस्य जीवनमुक्तिं वाप्नुयात् यो नारायण आत्मरूपीति यज्जानाम्यहं तत्त्वतः यस्मिन् सर्वमिदं प्रकल्पितमहोरज्वां यथा हि वृथा मायया विनिवर्तकं निजमहो ब्रह्मेति यः श्रूयते नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम् ब्रह्मैक्यं निजपावनं सुरुचिरं मायाविहीनं परं ज्ञात्वा सर्वमतीत्य मयिकमिदं जीवेश विश्वादिकं यस्मिन् नित्यमहं जले जलमिव प्राप्यैकतां संस्थितः नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम् एकस्मिन् कथमीदृशं जगदिदं मायापि वा भाव्यते नैकस्मिन्नितरस्य भाविति यत्सत्यं श्रुतेः सम्मतम् द्वैतं हेतुरहो भयस्य गदितं ज्ञात्वैक्यमालम्बय च नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम् वन्ध्यापुत्रजनिर्यथैव किल धेतुस्तथैव मृषा विश्वम् तस्यश्च कारणं तदपि चेन्मिथेन्द्रजालादिवत् यस्मिन्नैव जगन्न हेतुरपि या मायास्य वा प्रस्फुरेत् नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम् भ्रान्तयुत्थं यदि वा भवेद् भवतु तज्जीवेश विश्वादिकं मायामात्रमिदं न मेऽस्ति नितरां भ्रान्तेरधिष्ठानतः यस्मिन् भ्रूम्नि नरश्च यो विदिति वा नामापि न श्रूयते नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम् जीवनमुक्तिप्रदं शोद्धं श्रीनारायणपञ्चकं पठनाच्च श्रवणादस्य जीवनमुक्तिं वाप्नुयात् यो नारायण आत्मरूपीति यज्जानाम्यहं तत्त्वतः
यस्मिन् सर्वमिदं प्रकल्पितमहोरज्वां यथा हि वृथा मायया विनिवर्तकं निजमहो ब्रह्मेति यः श्रूयते नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम् ब्रह्मैक्यं निजपावनं सुरुचिरं मायाविहीनं परं ज्ञात्वा सर्वमतीत्य मयिकमिदं जीवेश विश्वादिकम् यस्मिन् नित्यमहं जले जलमिव प्राप्यैकतां संस्थितः नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम् एकस्मिन् कथमीदृशं जगदिदं मायापि वा भाव्यते नैकस्मिन्नितरस्य भाविति यत् सत्यं श्रुतेः सम्मतम् द्वैतं हेतुरहो भयस्य गदितं ज्ञात्वैक्यमालम्बय च नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम् वन्ध्यापुत्रजनिर्यथैव किल धेतुस्तथैव मृषा विश्वं तस्यश्च कारणं तदपि चेन्मिथेन्द्रजालादिवत् यस्मिन्नैव जगन्न हेतुरपि या मायास्य वा प्रस्फुरेत् नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम् भ्रान्तयुत्थं यदि वा भवेद् भवतु तज्जीवेश विश्वादिकम् मायामात्रमिदं न मेऽस्ति नितरां भ्रान्तेरधिष्ठानतः यस्मिन् भ्रूम्नि नरश्च यो विदिति वा नामापि न श्रूयते नित्यं तं वदरीश्वरं गुरुवरं सच्चित्सुखं नम्यहम् जीवनमुक्तिप्रदं शुद्धं श्रीनारायणपञ्चकं पठनाच्च श्रवणादस्य जीवनमुक्तिं वाप्नुयात्। इति श्री बद्रीनारायणस्तोत्रं सम्पूर्णम्।